अस्मत् श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणीकृतविदुः वलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। इदानीम् अद्य चिन्तनावसरे साधर्म्यवैधर्म्यप्रकरणम् आरब्धं खलु चिन्तनं, तस्य द्वितीयभागः अद्य किञ्चित् कुर्मः। एतत्तु ह्यस्तनविचारे एव आगतं गुणादिः इति। गुणाक्रियाशून्यत्वम् इति वक्तव्यम् अस्ति चेत् तदर्थं गुणक्रियाशून्यत्वम् इत्युक्ते आदिक्षणे घटादौ अभिव्याप्तिः भवति। अतः किं वक्तव्यं, गुणवद् अवृत्तिधर्मवत्वं कर्मवद् अवृत्तिपदार्थविभाजक उपाधिमत्वम् इति वदामः चेत् तत्र पदार्थविभाजक उपाधिमत्वम् आकाशे न भवति, तत्तु द्रव्य विभाजक उपाधिमत्वमेव वर्तते इति। तत्र आकाशादिषु तदा घटादिषु अपि अव्याप्तिः न भवति इति कारणात् तत्र एवं वक्तव्यम् अस्ति इति उक्तं। तदेव सामान्यपरिहीनास्तु सर्वे जात्यादयो मताः इत्युक्तं। सामान्यपरिहीनाः तु सर्वे जात्यादयः मताः। जाति आदयः, जाति इत्युक्ते सामान्य आदयः, सामान्य आदयः इत्युक्ते सामान्य विशेष समवाय अभावः। ते सर्वे सामान्यपरिहीनाः तु मताः। सामान्येन परिहीनाः इत्युक्ते सामान्य अभाववन्तः। तेषु सामान्यं नास्ति। केषु? सामान्य विशेष समवाय अभावेषु सामान्यं नास्ति। तदेव ग्रन्थकारः अत्र विवरणं ददाति। सामान्येति सामान्य अनधिकरणत्वं सामान्यादीनां साधर्म्यम् इति वदति। सामान्य अनधिकरणत्वं नाम सामान्यं कुत्र कुत्र वर्तते? द्रव्ये वर्तते, गुणे वर्तते, कर्मसु वर्तते, द्रव्यगुणकर्मसु वर्तते। अतः तत्र सामान्यम् अधिकरणं भवितुम् अर्हति। किन्तु सामान्यविशेषसमवाय अभावेषु सामान्यं न वर्तते इति चेत् तत्र सामान्यस्य अनधिकरणमेव स्यात्, अधिकरणं भवितुं नार्हति इत्येव वदति ग्रन्थकारः। सामान्य अनधिकरणत्वं सामान्यादिचतुर्षु तेषु तत्र विद्यमानः साधर्म्यम् इति वदति। पारिमाण्डल्यभिन्नानां कारणत्वम् उदाहृतम्। पारिमाण्डल्यभिन्नानाम् इत्युक्ते पारिमण्डलम् इत्युक्ते किं वदति ग्रन्थकारः इति पश्यामः। अणुपरिमाणवन्तः इति वदति। तदा पारिमाण्डल्यभिन्नानां कारणत्वं तत्र वर्तते इति वदति। तत्र पारिमाण्डल्य इति पारिमाण्डल्यम् अणुपरिमाणम् इत्युक्ते द्रवणकमपि अणुपरिमाणमेव। तत्रापि महत्त्वं नास्ति, प्रत्यक्षं न भवति। अतः पारिमाण्डल्यम् अणुपरिमाणं, तत्रापि द्रवणकम् इत्येव उक्तं अणुपरिमाणेन तदपि स्वीकर्तुं शक्यते इत्यपि वादः। पारिमाण्डल्यम् अणुपरिमाणं भवति तेषां भिन्नानाम्। अतः अणुपरिमाणानां न कस्य अणोः न कस्यापि परमाणोः न कस्यापि कारणत्वम् इति उक्तं खलु। अतः पारिमाण्डल्ये भिन्नानामेव। अतः अणुपरिमाणानां, परमाणुपरिमाणानां, द्रवणकपरिमाणानां भिन्नाः ये सन्ति तेषामेव कारणत्वं, तद्भिन्नानां कारणत्वम् उदाहृतं। तेषामेव कारणत्वं वर्तते, न तु अणुपरिमाणे कारणत्वं वर्तते इति। अणुपरिमाणं तु न कस्यापि कारणम्, अणुपरिमाणं कारणं न भवति। तद्धि स्वाश्रय आरब्धद्रव्यपरिमाण आरम्भकं भवेत्। कथम्? अस्माकं चिन्ता एवं, जिज्ञासचिन्ता एवं अस्ति खलु। अणुना द्रवणकम् उत्पादयति, द्रवणकेन त्रिणकं, त्रिणकात् प्रभृति अस्माकं प्रत्यक्षगोचरं भवति, महत्त्वं वर्तते इत्येव खलु वयं चिन्तयामः। अतः इति एवं नास्ति। तत्र परमाणुः कस्यापि कारणं न भवति। परमाणुज्ञानमेव कारणं भवति, परमाणुविषयत्वं तत्र न कारणं भवति इति कारणं नास्ति। यतः कारणं भवति चेत् किं भवति? यदि त्रिणके किं भवति? कारणम् अस्ति, प्रत्यक्षं भवति चेत् तदर्थम् उत्पाद्यमानः पदार्थः तेन उत्कृष्टं भवति। यदि कपालः अस्ति, कपाले घटः उत्पद्यते चेत् कपालात् उत्कृष्टमेव भवति खलु घटम्, एवमेव भवति। तदा यदा परमाणुः यदि कारणं वदामः, परमाणोः उत्कृष्टं किं भवति? तत्र एवं वदामः चेत् महदारब्धं यदि वदामः, स्वसमानजातीय स्वोत्कृष्टपरिमाणजनकत्वम् इति।
तत्र जनकत्वनियमं कथं भवति? स्वसमानजातीयमेव तत्र उत्पादयति, तदपि स्व उत्कृष्टपरिमाणजनकत्वं स्वस्य स्वस्मात् उत्कृष्टमेव भवति उत्पद्यमानः वस्तुः इति नियमः अस्ति। यदि महदारब्धस्य महत्तरत्वं तद्वत् यदा अणुजन्यस्य वयं वदामः चेत् तत्र महत्त्वत्वं न भवति, अणुतरत्वप्रसङ्गम्। अणुरेव दृश्यमानः नास्ति, तदा प्रत्यक्षः नास्ति। अणुतरत्वम् अणुतमत्वम् इति गच्छति चेत् न कस्यापि प्रत्यक्षं स्यात्, तदा कस्यापि उत्पत्तिरेव द्रष्टुं न शक्नुमः। अतः अणुः न कस्यापि कारणम् इत्युक्तम्। एवं परममहत्परिमाणम् अतीन्द्रियसामान्यं विशेषाश्च बोध्याः। एवमेव परममहत्परिमाणं यत्र वर्तते आकाशे काले दिशि सर्वत्र वर्तते खलु, तत्र अतीन्द्रियसामान्यम् अतीन्द्रियविषयाणि अपि विशेषाश्च परमाणुषु व्यावर्तकाः ये विशेषाः तत्रापि बोध्याः। तेषां भिन्नेषु एव कारणत्वं तत्र वर्तते, अन्यत्र नास्ति। तेषां भिन्नेषु तु कारणत्वं साधर्म्यम् इत्युक्तम्। समवायिकारणत्वं द्रव्यस्यैवेति विज्ञेयं, गुणकर्ममात्रवृत्तिज्ञेयम् अथापि असमवायिहेतुत्वम् इत्युक्तम्। अस्माभिः पठितं साधारणतया वयं किं चिन्तयामः? यदि समवायिकारणत्वं नाम सर्वदा द्रव्ये एव भवति, द्रव्यस्य एव समवायिकारणत्वं वर्तते। असमवायिकारणत्वं कर्मणि वर्तते, गुणेषु वर्तते, गुणकर्मसु एव असमवायिकारणत्वं वर्तते इत्येव अस्माभिः चिन्तितं खलु, एवमेव वर्तते। तदेव अत्र अस्माभिरपि चिन्तितं वर्तते। द्रव्यस्य एव समवायिकारणत्वं विज्ञेयं, द्रव्यस्य समवायिकारणत्वं वर्तते इति स्वीकर्तुं शक्नुमः। गुणकर्ममात्रवृत्ति अथापि असमवायिहेतुत्वम्, असमवायिकारणत्वं, हेतुत्वम् इत्युक्ते असमवायिकारणत्वं ज्ञेयं गुणकर्ममात्रवृत्ति। गुणकर्ममात्रवृत्तिषु असमवायिकारणत्वमस्ति, एवमेव खलु वयं गृह्णीमः। किन्तु ग्रन्थकारः किं वदति? समवायि इति स्पष्टं, समवायिकारणत्वं द्रव्यस्य एव इति स्पष्टं, तत्र किञ्चित् वक्तुं न आवश्यकमस्ति। किन्तु तत्र गुणकर्ममात्रवृत्ति इति उक्तं खलु, गुणे इति असमवायिकारणत्वं गुणकर्मभिन्नानां वैधर्म्यं, न तु गुणकर्मणोः साधर्म्यम् इत्यत्र तात्पर्यम्। अत्र वदति गुणकर्मणोः साधर्म्यम् अत्र न उक्तं, गुणकर्मणोः असमवायिहेतुत्वं साधर्म्यम् इति नाक्तं, गुणकर्मभिन्नानां वैधर्म्यम् इति वक्तुमेव गुणकर्ममात्रवृत्ति इत्यर्थस्य। गुणकर्ममात्रवृत्ति इति नास्ति, गुणकर्मभिन्नानामेव वैधर्म्यं, गुणकर्मेषु वर्तमानः इति न स्वीकर्तव्यं। किमर्थम् इत्युक्ते गुणम् आत्मगुणाः अपि भवन्ति खलु, आत्मनि तत्र अतिव्याप्तिः भवति खलु, तद्वारणार्थमेव एतदुक्तम्। एवम् उक्तं चेत् अस्माकं संशयः भवति, एतावत्पर्यन्तं सर्वमपि साधर्म्यमेव उक्तं खलु, इदानीम् एकवाक्येन वैधर्म्यम् इति यदा समवायिकारणत्वं द्रव्यस्य एव इति विज्ञेयं, तत्र समवायिकारणत्वमस्ति, एतावत्पर्यन्तं सर्वमपि अस्माकं साधर्म्यमेव उक्तं। तत्र यदि गुणकर्ममात्रवृत्तिज्ञेयम् अथापि असमवायिहेतुत्वम्, अत्र वैधर्म्यं कथं चिन्तयामः, कथं चिन्तयितुं शक्यते? एतावत्पर्यन्तं साधर्म्यमेव उक्तं चेत् अत्र अस्माभिः एवमेव गृहीतुं शक्यते खलु, गुणकर्ममात्रवृत्तिरेव असमवायिहेतुत्वं स्वीकर्तुं शक्यते खलु इत्युक्ते तदेव ग्रन्थकारः वदति, अथवा वैधर्म्यं त्यजतु, साधर्म्ये अथवा असमवायिकारणवृत्ति सत्ताभिन्नजातिमत्वं तदर्थः। तस्य अर्थः किं भवति? असमवायिकारणवृत्ति, असमवायिकारणवृत्ति तु गुणेषु कर्मसु वर्तते एव, वृत्तित्वं तत्र वर्तते एव, किन्तु सत्ताभिन्नजातिमत्वं। यदि सत्ताभिन्नजातिमत्वं न वदामः किं भवति? द्रव्येषु अपि असमवायिकारणत्वं गच्छति। सत्ताजातिः द्रव्येषु अपि भवति खलु, द्रव्यगुणकर्मसु एव वर्तते। यदि सत्ताभिन्नं न वदामः तदा द्रव्येषु अपि असमवायिकारणत्वं सङ्गच्छति, तत्र अतिव्याप्तिः स्यात्। अतः असमवायिकारणवृत्ति सत्ताभिन्नजातिमत्वं कुत्र वर्तते? गुणत्वजातो कर्मत्वजातो वर्तते।
इत्यपि स्वीकर्तुं शक्यते इति। तेन एवम् उक्तेन किं भवति ज्ञानादीनाम् असमवायिकारणत्वविरहे अपि न व्याप्तिः। यदि मनसि आत्मनि ज्ञानम् इच्छा सुखं दुःखं द्वेषः प्रीतिः इति एतत् सर्वमपि उत्पद्यते खलु तेषाम् असमवायिकारणत्वं यद्यपि नास्ति चेदपि तत्र अव्याप्तिः इति वक्तुं न शक्यते इति कारणात् तत्र किम् उच्यते गुणकर्मणोः साधर्म्यम् इति नास्ति गुणकर्मणोः गुणकर्मभिन्नानां वैधर्म्यं स्वीकर्तुं शक्यते अन्यदा असमवायिकारणवृत्ति सत्ताभिन्नजातिमत्वम् इति तस्य अर्थः स्वीकर्तुं शक्यते इति ग्रन्थकारस्य अभिप्रायः। अन्यत्र नित्यद्रव्येभ्यः आश्रितत्वम् इह उच्यते। अन्यत्र नित्यद्रव्येभ्यः अन्यत्र नित्यद्रव्येभ्यः अन्यत्र इत्युक्ते नित्यद्रव्येभ्यः भिन्नाः ये वर्तन्ते ते अन्यत्र नित्यभिन्नेभ्यः नित्यद्रव्येभ्यः भिन्नाः ये तेषाम् आश्रितत्वम् इह साधर्म्यरूपेण उच्यते इति ग्रन्थकारः वदति। तदेव समवाय असमवायकारणत्व साधर्म्य कथनं तत्र उक्तम्। अन्यत्र इति नित्यद्रव्याणि कुत्र कुत्र वर्तते नित्यद्रव्याणि तु पृथिवी अप्पु तेजो वायु तेषां नित्यपरमाणूनां वर्तते आकाशादि पञ्चके वर्तते पृथिव्यादि चतुष्टय परमाणुवृत्तौ वर्तते परमाणुषु वर्तते तथा च आकाशादि पञ्चके च वर्तते ते तु नित्यद्रव्यत्वं तत्र वर्तते। नित्यद्रव्याणि परमाणु आकाशादीनि विहाय इत्युक्ते ते न आगच्छन्ति अत्र साधर्म्यरूपेण तेषां त्यक्त्वा तेषां तदा तान् विहाय इत्युक्ते नित्यद्रव्याणां पृथिव्यादि चतुर्षु वर्तमानानां परमाणूनां तत्र आकाशे आदि पञ्चके वर्तमानाः आकाशादि पञ्चकानां च नित्यद्रव्यत्वं वर्तते। नित्यद्रव्याणि परमाणु आकाशादीनि तान् विहाय अन्यत्र आश्रितत्वं साधर्म्यम् अन्यत्र सर्वमपि आश्रितत्वं तु समवायादिसम्बन्धेन वृत्तिमत्वम्। आश्रितत्वम् इत्युक्ते किं समवायादिसम्बन्धेन सम्बन्धः समवाय आदि इत्युक्ते अतः तत्र सम्बन्धेन वृत्तिमत्वं तत्र वर्तते केनापि सम्बन्धेन तत्र वर्तते। विशेषणतया नित्यानामपि कालादौ विशेषणतया यदि विशेषणतया इत्युक्ते कालिकविशेषणतया कालः सर्वाधारः खलु सर्वत्र वर्तते खलु तत्र आकाशादिपञ्चकं भवतु पृथिव्यादि परमाणुः भवतु किमपि भवतु कालः सर्वाधारः तत्र वर्तते खलु विशेषणतया नित्यानामपि कालादौ वर्तते खलु तत्र अभिव्याप्तिः स्यात् खलु इत्युक्ते न अतः अस्माभिः किं वक्तव्यं कालादिभिन्नत्वे सति आश्रितत्वं समवायसम्बन्धेन वृत्तिमत्वम् इति वक्तव्यं भवति। अन्यथा सर्वाधारसम्बन्धतया भिन्नं वृत्तिमत्वम् इत्यपि वक्तुं शक्यते अस्माभिः। क्षित्यादीनां नवानां तु द्रव्यत्वं गुणयोगिता इति कार्यक्रमः। क्षिति आदीनां पृथिवी आदीनां नवानां तु नवद्रव्याणाम् एतावत्पर्यन्तं पदार्थस्य किं किम् उच्यते इति उक्तम् आसीत्। इदानीं केवलं द्रव्यप्रकरणे प्रविशति ग्रन्थकारः। क्षित्यादीनां नवानां तु पृथिव्यादिनवानां तु द्रव्यत्वं गुणयोगिता द्रव्यत्वजातिमत्वं गुणयोगिता गुणवत्वं च द्रव्याणां साधर्म्यं द्रव्याणामपि साधर्म्यं वर्तते इति। इदानीं द्रव्यस्यैव विशिष्य साधर्म्यं वक्तुम् आरभते क्षित्यादीनामिति स्पष्टम् इति द्रव्यमात्रसाधर्म्ये द्रव्यमात्रेषु द्रव्यमात्रम् इत्युक्ते सर्वद्रव्येषु नवद्रव्येषु साधर्म्यं किं भवति द्रव्यत्वजातिमत्वं गुणवत्वं च साधर्म्यं। क्षितिर्जलं तदा तेजः पवनो मन एव च। क्षितिः जलं तेजः पवनः मनः पञ्च वर्तन्ते। तदा क्षितिरिति तदा किं वदति पृथिव्यप्तेजो वायुमनसां किं भवति तत्र अग्रिमपङ्क्तौ वर्तते परत्वापरत्वमूर्तत्व क्रियावेगाश्रया अमी इति वर्तते तत्र। अतः पृथिव्यप्तेजो वायुमनसां परत्वापरत्वं
परत्वापरत्वम् इत्युक्ते परत्ववत्वम् अपरत्ववत्वं मूर्तत्ववत्वं वेगवत्वं कर्मत्ववत्वम् एते सर्वेपि साधर्म्यं भवति इति अत्र न लिखितं मया यदि शक्यते चेत् तत्र लिखामि न च यत्र घटादौ परमं परत्वम् अपरत्वं नोत्पन्नं तत्र अव्याप्तिः यदि उत्पत्तिकालीनघटः भवतु घटः भवतु तत्र अपेक्षा बुद्ध्या अस्माकं परत्वं वा अपरत्वान् नोत्पन्नं तत्र तु अव्याप्तिः भवति खलु इति पूर्वपक्षस्य वादः तदा किं वक्तव्यं तत्र परत्वादिसमानाधिकरणद्रव्यत्वव्याप्यजातिमत्वस्य विवक्षितत्वात् एवं वक्तुं शक्यते अस्माभिः परत्वादिसमानाधिकरणद्रव्यत्वव्याप्यजातिमत्वम् इत्यपि उक्तं तदा अपरत्वस्थाने अपरत्वादिसमानाधिकरणद्रव्यत्वव्याप्यजातिमत्वम् इत्यपि वक्तुं शक्यते मूर्तत्वं नाम किम् अस्माकं तु एतावत्पर्यन्तं मूर्तत्वं नाम यत्र क्रिया वर्तते मूर्तद्रव्याः इति वयं वदामः खलु किन्तु अत्र ग्रन्थकारः किं वदति मूर्तत्वम् इत्युक्ते अपकृष्टपरमाणुत्वम् अपकृष्टपरिमाणवत्वम् अपकृष्टपरिमाणं सर्वत्र वर्तते अपकृष्टपरिमाणत्वं तत्परिमाणात् किमपि परिमाणम् अपकृष्टं नास्ति उत्कृष्टम् अन्यत् अपकृष्टं नास्ति तच्च येषामेव अपकृष्टपरिमाणत्वमपि तेषामेव क्षितिः जलं तेजः पवनः मनः तेषु एव गगनादिपरिमाणस्य कुतः अपि अपकृष्टत्व अभावात् गगनादिपरिमाणम् इत्युक्ते आकाशदिकम् आकाशकालादिगात्मासु उत्कृष्टपरिमाणमेव वर्तते अपकृष्टपरिमाणत्वं तत्र कुत्रापि नास्ति इति वदति पूर्ववत् यदि तेषु परत्वापरत्वविषये अस्माकम् उक्तं खलु तद्वदेव अत्रापि कर्मवत्वं स्वकर्मसमानाधिकरणद्रव्यत्वव्याप्यजातिमत्वम् इति वदामः तत्र अतिव्याप्तिवारणाय कुत्र कालिकेषु अतिव्याप्तिवारणाय एवं वक्तुं शक्यते वेगवत्वं वेगवद्वृत्तिद्रव्यत्वव्याप्यजातिमत्वं च भोग्यम् एतावत्पर्यन्तं कर्मसमानाधिकरणं परत्वसमानाधिकरणम् अपरत्वसमानाधिकरणम् इत्येव खलु उक्तं ग्रन्थकारेण इदानीं वेगवत्वे वेगवद्वृत्ति द्रव्यत्वव्याप्यजातिमत्वम् इत्युक्तं द्वयमपि समानमेव भवति वेगसमानाधिकरणद्रव्यत्वव्याप्यजातिमत्वम् इत्यपि वक्तुं शक्यते वेगवद्वृत्तिद्रव्यत्वव्याप्यजातिमत्वम् इत्यपि वक्तुं शक्यते अत्रापि कर्मसमानाधिकरणम् इत्यपि वक्तुं शक्यते कर्मवद्वृत्तिद्रव्यत्वव्याप्यजातिमत्वम् इत्यपि वक्तुं शक्यते तत्र भेदः किञ्चिदपि न भवति इति क्षित्यतेजो वायुमनसां साधर्म्यकथनम् परापरत्वमूर्तत्व क्रिया वेगाश्रयामि एवमेव वेगः इत्युक्ते संस्कारः इति अस्माभिः पठितमेव खलु क्रिया इत्युक्ते कर्मवत्वं वेगम् इत्युक्ते वेगवत् सर्वमपि अत्र एतत्तु तत्र पूर्वम् आगन्तव्यम् अस्ति किन्तु अत्र लिखितमस्ति परापरत्वमूर्तत्व क्रिया वेगाश्रयामि इति अनन्तरं कारिका वर्तते कालखात्मदिशां सर्वगतत्वं परमं महत् सर्वगतत्वं गम्लुगतो इति धातोः अर्थं यत् स्वीकुर्मः सर्वगतत्वं नाम किं वयं स्वीकुर्मः सर्वगामित्वं सर्वत्र यत्र गच्छति सर्वत्र यत्र वर्तते स सर्वगतत्वम् इति वयं वदामः खलु किन्तु ग्रन्थकारः किं वदति कालम् इत्युक्ते कालः ख इत्युक्ते आकाशम् आत्मा दिशा इत्युक्ते दिक् काले आकाशे आत्मनि दिशि च सर्वगतत्वं नाम सर्वगामित्वं नास्ति इति किं वदति सर्वगतत्वं नाम सर्वमूर्तसंयोगित्वम् इति वदति तत्र अपकृष्टमिति एतत् पूर्वम् अत्र उक्तं खलु अपकृष्टम् इत्युक्ते किं भवति अपकर्षः अनाश्रयः परिमाणः यत्र वर्तते इत्युक्ते पृथिव्यां वर्तते जले वर्तते तेजसि वर्तते वायुः वर्तते एतदेव पूर्वकालिकायाम् उक्तम् अस्ति अपकृष्टपरिमाणत्वमिति अत्र किं सर्वमूर्तसंयोगित्वम् इत्युक्तं खलु सर्वमूर्तसंयोगित्वं पृथिवी जलं तेजः वायुः मनः एतत् मूर्तद्रव्याः भवन्ति
तत्र सर्वगतत्वं सर्वमूर्तसंयोगित्वम् इत्युक्ते कालः भवतु आकाशं भवतु आत्मा भवतु दिक् भवतु एतेषां सर्वेषामपि मूर्तद्रव्येषु पृथिव्यप्तेजो वायु मनस्सु सर्वगतत्वं नाम सर्वमूर्तसंयोगित्वं सर्वत्र अणुषु प्रत्येककणेषु तत्र व्याप्यत्वं तत्र सर्वत्वं वर्तते अतः सर्वगतत्वं परममहत्परिमाणञ्च यत्र कुत्रापि पृथिव्यां भवतु जले भवतु तेजसि भवतु वायौ भवतु मनसि भवतु तेषां सर्वगतत्वं परं महत्परिमाणत्वं कालस्य वर्तते आकाशस्य वर्तते आत्मनि वर्तते दिशि अपि वर्तते इति तदेव परममहत्त्वत्वं नाम जातिविशेषः परममहत्त्वं परममहत्त्वम् इत्युक्ते आकाशादीनां भवति इति अस्माकं पठितं खलु परममहत्त्ववत्वम् इत्युक्ते जातिविशेषः कथं जातिः तत्र सिद्ध्यति इत्युक्ते तदा वदति अन्यदा यदि जातिः न सिद्ध्यति इति वदति चेत् यदि स्वीकरोति न चेत् तदा अपकर्ष अनाश्रयपरिमाणवत्वम् अपकर्ष अनाश्रयपरिमाणवत्वम् इत्युक्ते अपकर्षः अनाश्रयः परिमाणः तेषां ते के भवन्ति पृथिवी जलं तेजः वायुः भवन्ति एतेषां चतुर्षाम् अपकर्ष अनाश्रयपरिमाणत्वं परिमाणवत्वं वर्तते इति तदेव तदनन्तरं क्षित्यादि पञ्चभूतानि चत्वारि स्पर्शवन्तिः क्षित्यादि इति क्षित्यादि इत्युक्ते क्षिति आदि पृथिवी आदि पृथिव्यप्तेजो वायुवाकाशानां भूतत्वं पञ्चभूताः वर्तन्ते खलु भूतत्वं तेषां वर्तते भूतत्वं पञ्चभूताः इति वदन्ति खलु भूतत्वं नाम किम् इति प्रश्नः तच्च बहिरिन्द्रियग्राह्यविशेषगुणवत्वम् इति तच्च भूतत्वं नाम बहिरिन्द्रियग्राह्यविशेषगुणवत्वं बहिरिन्द्रियं यदि बहिः न वदामः तत्र तु अतिव्याप्तिर्भवेत् तत् पश्यामः बहिरिन्द्रियग्राह्यविशेषगुणवत्वं बहिरिन्द्रियग्राह्यविशेषगुणाः के भवन्ति रूपं रसः गन्धः स्पर्शः शब्दः रूपं चक्षुषा गृह्यते रसः जिह्वया गृह्यते गन्धः घ्राणेन गृह्यते स्पर्शः त्वचा गृह्यते शब्दः श्रोत्रेण गृह्यते एते सर्वेपि विशेषगुणाः बहिरिन्द्रियग्राह्यविशेषगुणवत्वमेव भूतत्वं पञ्चभूतानि इत्युक्ते क्षित्यादि पञ्च पृथिव्यप्तेजो वायुवाकाशानाम् इति आकाशशब्दः उत्पद्यते अतः पञ्चभूतानि तेषु चत्वारि अनन्तरम् अत्र ग्राह्यत्वं लौकिकप्रत्यक्षस्वरूपयोग्यत्वं भोग्यं प्रत्यक्षम् इत्युक्ते मानसिकप्रत्यक्षं वा ज्ञानलक्षणाप्रत्यक्षं वा लक्षणया यत् प्रत्यक्षं भवति योगिनां प्रत्यक्षं यद् भवति तद्वा नास्ति केवलम् अस्माभिः लौकिकप्रत्यक्षस्वरूपयोग्यत्वमेव अत्र उक्तं स्वरूपयोग्यत्वं तदेव उक्तम् अस्ति तेन ज्ञातः घटः इति प्रत्यक्षे ज्ञानस्यापि उपनीतभानविषयत्वात् तत्र आत्मनि न अतिप्रसङ्गः अतः ज्ञातः घटः इत्युक्ते ज्ञातः घटः मया ज्ञातः घटः इति अनुव्यवसायज्ञानः अस्ति खलु तत्र चक्षुषा सन्निकर्षः वर्तते वा इत्युक्ते चक्षुषा सन्निकर्षः नास्ति ज्ञानेनैव वर्तते तदैव योगिनामपि यदि प्रत्यक्षं भवति तत्र आत्ममनसंयोगः वर्तते वा तेन वर्तते तेषां विषयत्वे एव किञ्चिदपि नास्ति तद्विषयकज्ञानमेव तेषां वर्तते अनागतमपि दृश्यन्ते आगतमपि दृश्यन्ते वर्तमानमपि चक्षुषि बन्धनं कृत्वा अपि तेषां सर्वमपि अवगतं भवति तत्र विषयतायाः कारणं वा किञ्चिदपि कारणं प्रत्यक्षस्य नास्ति योगिजनानां तत्र ज्ञानमेव कारणं भवति इति अतः न वा लौकिकप्रत्यक्षविषयरूपादिमपि परिमाणादौ अतिव्याप्तिः लौकिकप्रत्यक्षविषयत्वं रूपम् अस्ति खलु तादृशरूपपरमाण्वादिषु अतिव्याप्तिः परमाणु अपि स्वरूपयोग्यत्वं वर्तते
वर्तते खलु, रूपमपि वर्तते खलु इत्युक्ते तत्र स्वरूपयोग्यत्वात् तत्रापि वर्तते खलु इत्युक्ते महत्त्वलक्षणकारणान्तरसन्निधानात् च न प्रत्यक्षत्वं तत्र महत्त्वं नास्ति, उद्भूतरूपत्वं नास्ति। अतः एव यद्यपि तत्र स्वरूपयोगित्वं वर्तते, रूपवत्वं वर्तते, तथापि सः प्रत्यक्षः न भवति इति उक्तम्। अथवा आत्मवृत्तिविशेषगुणवत्वं तत्त्वम् अथवा आत्म अवृत्तिविशेषगुणवत्वम्। अन्यथा वयम् एवमपि वक्तुं शक्नुमः, यतः आत्मगुणाः तेषु नास्ति इति तत्र विहाय तेषु तद्विहाय एव अस्माकं वक्तव्यम् अस्ति। अतः आत्म अवृत्तिविशेषगुणवत्वम् एव तेषां चित्यादिपञ्चभूतानां साधर्म्यं, तेषाम् आत्म अवृत्तिविषयत्वम्। आत्मनि यः जायते तेषु गुणेषु तत्र अवृत्तित्वमेव चित्यादिपञ्चभूतानां साधर्म्यम् इति उक्तम्। इति चित्यप्तेजो वायुवाकाश साधर्म्यकथनं चत्वारि इति चत्वारि स्पर्शवन्तिः क्षिति पृथिवी अप् तेजः वायुः एतेषु चतुर्षु एव स्पर्शवत्वं वर्तते इति। तदा अन्यत् अस्ति, अत्रापि कारिका नास्ति इति मन्ये, द्रव्यारम्भश्चतुर्षु स्यात्। द्रव्यारम्भमपि चतुर्षु एव द्रव्यारम्भः पृथिवी अप् तेजो वायुषु चतुर्षु तेषु एव द्रव्यस्य आरम्भकत्वं वर्तते। न च द्रव्य अनारम्भके घटादौ उत्पत्तिकालीनात् पूर्वं तत्र घटः नास्ति खलु, तदा अव्याप्तिः खलु घटादौ इत्युक्ते तत्र द्रव्यसमवायकारणवृत्ति द्रव्यत्वव्याप्य जातिमत्यस्य विवक्षितत्वात् इति वक्तुं शक्यते। तेन तत्र अतिव्याप्तिः न भवति इति। धन्यवादाः। अवशिष्टं यदा कदापि समयः लभ्यते चेत् अद्य आचार्याणां कक्षा भवति इति मन्ये, यदा कदापि चिन्तनावसरः लभ्यते चेत् तत्र पश्यामः। धन्यवादाः, नमस्काराः।